ओम पूर्णमद। ओम वक्रतुंड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा। ओम गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ओम सहना ववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। अस्तु। नमस्ते महोदय। नमस्ते। गतकक्षायां वयं किं पठितवन्तः? समासानां विषये किं पठितवन्तः? कः समासः पठितवन्तः? प्रादिसमासः। प्रादिसमासः। रुक्मिणी महोदय, प्रादिसमासः नाम किम्? प्रा इति उपसर्गः। So so all the samasas beginning with those upasargas. द्वाविंशति उपसर्गाः सन्ति। Ah, तेषां सुबन्तेन यदा समापनं भवति तस्य प्रादिसमासः इति उच्यते। उदाहरणं किम्? प्रभेदः। प्राचार्यः, तस्य प्राचार्य। क्रियावाक्यं किम्? विग्रहवाक्ये नूतनपदम् आगच्छति। सत्यं, प्रगतः आचार्यः प्राचार्यः। मधुमती महोदय, अन्यम् उदाहरणं ददातु। प्रपितामहः पितामहस्य अग्रे यः नाट् अस्ति यः गतः प्रपितामहः। तत्र तु प्रगतः इत्यस्य उदाहरणार्थं प्रपितामहः इति पदं दीयते. So that was just to indicate what pragatah means. Agre gatah. So agre gatah does not mean he went in front of somebody in a line or something like that, or when they are walking, he went in front of that. Who came after that? Before advanced promotion ityarthe. So prapitamaha, that was not an example of the samasa. That was just to show you what pragataha means. Okay. अहं स्लैड् मध्ये किञ्चित् लेखिष्यामि। सुभाषणं, तस्य विग्रहं किम्? शोभने शोभनं भाषितं सुभाषितम्। उत्तमं, शोभनं भाषितं सुभाषितम्।
रामु महोदय किमपि स्मरति वा उदाहरणं? न समस्या अस्ति अस्तु, प्रोफेसर्। चिन्ता नास्ति। राजश्री महोदय पठितवती वा प्रादिसमासस्य विषये? अहम् एकवारम् एव दृष्टवती महोदय। अस्तु, चिन्ता नास्ति, चिन्ता नास्ति। अत्र प्रगतः आचार्यः प्राचार्यः, तस्य अर्थः अस्ति आचार्यस्य उपरि कः यः कोऽपि अस्ति सः प्राचार्यः। उदाहरणार्थं मुख्याध्यापकः, प्रधानाध्यापकः। अत्र प्रगतः इति पदस्य अग्रे गतः इति अर्थः। यथा प्रपितामहः पितामहस्य अग्रे यः गतः, सो वन हू इज अहेड ऑफ पितामहः एवं। तत्र प्रपितामहः इति पदस्य पदं समस्तपदं नास्ति वा? प्रगतः पितामहः वा? That's what I thought. पश्यामः, प्रगतः पितामहः वा? Because he went ahead in the lineage. He was. Correct. विग्रहं किम्? It could be the same Pragatah Pitamahah. प्रकर्षणे प्रकर्षेण पितामहः। प्रकर्षेण पितामहः। प्रकर्षेण इत्युक्ते by lineage maybe. एवं वा? Yes, that's what I thought. By lineage he was ahead. In a high degree. Same sense. अस्तु, तस्य विग्रहं किम् इति अहं न जानामि, दृष्ट्वा अत्र स्थापयामि, परन्तु एतत्तु तस्य विग्रहं नास्ति। केवलम् अर्थं बोधयितुम् एवं मया लिखितं। प्रपितामहः इत्यस्य विग्रहं तु एतत् नास्ति। अस्तु। महोदय प्रश्नः। वदतु महोदय। अभिमुखः इति अभिगतं मुखं नास्ति वा? अत्र विशेषणविशेषभावः अस्ति वा? अस्तु। अभिगतं मुखं भवति वा? Yes. Abhigata ta. That face which has come in front of you or near you. Astu. Mahodaya, one more doubt. In the next slide. अहं दृष्ट्वा एतदपि वदामि महोदय, वक्ष्यामि। राजश्री महोदय। नमस्ते महोदय। दुराचारः पुरुषः, can we say दुष्टपुरुषः, दुष्पुरुषः? No, only should we stick to this particular duracharah purushah. एवं, so these are all किं वदामि, अस्वपद विग्रहं। So यथा ग्रामगतः अस्ति चेत् ग्रामं गतः तस्य विग्रहं,
ग्राम इति समस्तपदे अस्ति, गत इति समस्तपदे अस्ति, विग्रहे अपि ग्रामं गतः इति अस्ति। नूतनपदं किमपि नास्ति। अत्र नूतनपदं किमपि आगच्छति। दुष्पुरुषः, अत्र दुराचारः इति नूतनं पदम् अस्ति। अतः तस्य प्रभेदः अस्ति अस्वपदविग्रहः। So not the swapada that is in the samastapada. तस्य अस्वपदविग्रहे किमपि अन्यं पदं स्थापयितुं शक्नोमि वा, केवलं दुराचारः इति एव स्थापनीयं वा इति अहं न जानामि। तदपि दृष्ट्वा वदामि। अस्तु महोदय। अस्तु, मया लिखितं दृष्ट्वा वदामि। अस्तु, नैप्रभृतये पञ्चप्रभेदाः सन्ति। एतत् वयं दृष्टवन्तः। नैतत्पुरुषः, कुसमासः, गतिसमासः, प्रादिसमासः, उपपदसमासः। गतसप्ताहे प्रादिसमासं दृष्टवन्तः। अद्य उपपदसमासं पश्यामः। अस्तु, रुक्मिणी महोदय, भवती पठतु कृपया। उपपदसमासः उपपदं सुबन्तं शब्दान्तरेण नित्यं समस्यते। उपपदं नाम काचन संज्ञा। उपपदसमासे सर्वमपि पूर्वपद उपपद संज्ञायुक्तं भवति। उपपदम् अत्र अनुस्वारः। पदं उपपदं मकारस्य अस्तु। ओके। उपपदं नाम काचन संज्ञा सर्वमपि पूर्वपदम् उपपदस्य पूर्वपदम् उपपदसंज्ञायुक्तं भवति। तत्र उपपदम् इति टेक्निकल् टर्म् अस्ति संस्कृते। सो पुस्तके अपि मया दृष्टम् उपपदम् इत्युक्ते किम् इति। तत्र अपि न सम्यक् दीयते। सो देर् आर् मेनी सूत्रास् दट् डिफैन् वाट् इस् अ उपपद. So for our level, we just have to किं वदामि, अत्र पश्यन्तु, कुम्भं करोति इति कुम्भकारः इति एकम् उदाहरणम् अस्ति। विग्रहवाक्ये करोति इति एकं तिङन्तम् आगच्छति। एवं रीत्या भयङ्करः तस्य विग्रहमस्ति। भयङ्करोति इति भयङ्करः। यत्र प्रायः तिङन्तम् आगच्छति विग्रहवाक्ये, तत् उपपदसमासः इति अस्य स्तरे स्वीकुर्मः। परन्तु उपपदं नाम किम् इति सूत्राधारेण एव वक्तुं शक्नुमः। There are many sutras that define
what is an upapada? There isn't a very किं वदामि, predefined list of upapadas just like there is for upasargas. So for our level, if you see tingantam in the vigraham, then it is most likely a upapada samasa. So the niyama is upapadam plus kridanta makes it a upapada samasa. तृतीयम् उदाहरणं पठतु महोदय. उपपदम् निशां करोति इति निशाकरः. निशाकरः इत्युक्ते कः? चन्द्रः. चन्द्रः. धनं ददाति इति धनदः. अत्रापि स्वपदविग्रहं वा अस्वपदविग्रहं वा? स्वपदं इति मन्ये. स्वपदम् अस्वपदम्. अस्वपदं करोति इति पश्यतु, समस्तपदे नास्ति किल. करोति इति is something that we have introduced. Karoti, dadati, all these are not part of the samastapada. So when we introduce a new pada that is not in the samastapada, that is a aswapada vigraha. एतदपि पठतु. विग्रहवाक्ये तिङन्तं भवति, समस्तपदे तु न, यतः समासः सुबन्तयोः एव. परन्तु महोदय, तिङन्तं as such is not न दृश्यते समस्तपदे, परन्तु the कार्यं in a different form is there. सत्यं. पदस्य अर्थम् अवगमनार्थं तिङन्तस्य उपयोगं कुर्मः अत्र किल. किं वदामि, ग्रामगतः, तत्र किमपि अन्यं पदं न पदस्य उपयोगं न कुर्मः किल. श्वेताम्बरः, श्वेतम् अम्बरं यस्य सः, तत्रापि श्वेतम् अस्ति, अम्बरम् अस्ति. विभक्ति रूपेण सूचयति, तत्र क्रियापदरूपेण सूचयति. अतः एव मया उक्तं, यत्र यत्र विग्रहवाक्ये क्रियापदं दृश्यते सः प्रायः, not always, प्रायः उपपदसमासः. स्मरन्तु, समस्तपदे तु तिङन्तं न गच्छति. समस्तपदं केवलं सुबन्तं प्लस् सुबन्तमेव भवति किल. अन्तिमं वाक्यम्. उपपदसमासे समस्तपदं त्रिषु लिङ्गेषु भवितुम् अर्हति. तो भयङ्करः स्त्रीलिङ्गे भयङ्करः, भयङ्करं, भयङ्करी, भयङ्करः, भयङ्करी, भयङ्करं. शुभङ्करी इति पदमस्ति किल. शुभङ्करी, कस्य नाम? देव्याः नाम शुभङ्करी. शुभकरी, शुभङ्करी, शुभकरी. अभ्यासान् कुर्मः.
राजश्री महोदय प्रयत्नं करोतु। सूत्रं धरति इति सूत्रधरः। सूत्रधारः। सूत्रधारः। रामु महोदय प्रयत्नं करोतु। महोदय प्रश्नः हा श्रीः धरति इति श्रीधरः इति भवति किल, हा तादृशं सूत्रं धरति इति सूत्रधरः इति न भवति वा? तत्र टैपो अस्ति वा? अहं न जानामि, अहं केवलं पृच्छन् अस्मि एव। भगवतः नाम श्रीधरः इति एव आगच्छति किल? सत्यं सत्यं। पश्यामः तस्य विग्रहं किं भवति इति पश्यामः। परन्तु हा, सूत्रधारः इति पदं प्रायः पश्यामः लैक् काव्यार्थे सूत्रधारः आगच्छति so सूत्रधरः doesn't say सूत्रधारः इत्येव उच्यते इन काव्यानां। See, Bhagavan is referred to as Sutradhari. श्रीं धरति इति श्रीधरः। सत्यं। सूत्रधर इति पदमस्ति वा? सूत्रधारः इति पदमस्ति। आमाम् अहं जानामि, सूत्रधर इति अपि अस्ति वा इति। निच् प्रयोगः। सूत्रधरः सूत्रधारः। एवम् अस्ति चेत् सूत्रं धारयति इति किमर्थं नास्ति विग्रहे? सूत्रं धरति इति सूत्रधरः। सूत्रधारः अपि दत्तं तत्र। दत्तं वा? दत्तं सूत्रधारः इति केचित्। सूत्रधारः इति केचित्। So both of them refer to the same thing. Sutradhari, it's like in Sambodhana. So what kind of a shabda it is with the Sutradhara? Astra Pashyantu. Sutram dharati dharayati va. Dharati va. महोदय निच् अस्ति। निच् अस्ति, सत्यं। So it says Sutram Dharati Sutradharaha. Sutram Dharayati is also Sutradharaha. Sambandhena eva vigrahavakyam kartum shaknuमः। Sutram Dharati Dharayati. उत्तमः प्रश्नः, धन्यवादः महोदय। रामु महोदय प्रयत्नं करोतु। रामु महोदय नास्ति वा? पंगे जायते इति पंकजः। पंकजः स्त्रीलिंगे किं भवति? पंकजा। पंकजा नपुंसकलिंगे पंकजं। पंकजं। पंकजः इत्युक्ते कः? पंकजः मीन्स लिली, वाटर पॉन्ड, लिली। That is pankajam. Pankajah means Brahmaji. Brahma va? Brahmaji. Evam va? Brahma. He was born in Panka? He came out of the Nabi of Vishnu and is in the Pankaja. Nabhi kamalasya jatah Brahma. So Panke jayate va? Na kila? No. Panke jayate.
विष्णोः नाभ्याम् एकः पङ्कजः आगच्छति. That पङ्कजे तत् पङ्कजे ब्रह्मा अजायत. न अत्र पङ्क इत्युक्ते किम्? पङ्क इस् कल्मषं, जले कल्मषं. Slush. Slush. So is Brahma born from slush? That is the Prashna. Who does Pankajaha refer to? It is the lotus. Pankajam. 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 Saraswati. Pankajaka. Hello. Pankaja is Varun. Okay. Huh? Pankaja is Saraswati. Lakshmi va Saraswati? Lakshmi is Saraswati. Lakshmi. Pankajaka. It's like a bahuvrihi samasah, Mahodaya. Pankajaha Brahmaji. Katham. Is he born from the slush? That is the Prashna. महोदय महोदय तत्र पङ्कजः इति एव वक्तव्यम्. Pankajam jayate iti Pankajaja. No. So if it is Brahma, then is he born from the Panka? That's the Prashna. Na Mahodaya. So panke jayate iti pankajam eva. No, when we are referring to a Kamalam, it is Pankajam. When we are referring to Lakshmi, it is Pankaja. Prayaha atra Chandraha iti asti mama mataha. So when you look at the Chandra, it looks like he is coming out of the pond, right? When he is rising, it looks like he is coming out of the pond. Iti mama chintanam asti. Satyam va asatyam va aham na janam. Brahma is also referred to. Is Brahma referred to as Pankaja? I didn't realize that. I'm trying to remember the songs, Pankajasana. Oh, Pankajasana Pujita, but that's a different thing. He's sitting on the lotus. So Pankaja Asana, so that's different. Pankajam asanam yasya saha. Yeah. So, but Tatra, if it refers to Brahma, then it No, will be like it's a Bahuvrihi. no. How will it be Bahuvrihi? Can you do the Vigraha with Bahuvrihi? Okay, no. Okay, no, not Bahuvrihi. Yeah. The Brahma, the previous one in Aptes, it says Pankajaha Pum Pankaha Jaha Brahma Ka Viseshana. Katham bhavati tasya viseshanam aham na janami saha panke jatah iti. परंतु ब्रह्मस्य विषये one more name for Brahma is Pankaja. Evam va astu. Rajashri Mahoday. Vigraham kim bhavet? Shobhanam Sham Karoti. Sham karoti. Sham karoti iti Shankaraha. Sham ityukte?
शुभ शुभम सत्यम। रामनारायण महोदय, भवान् वक्तुं शक्नोति वा इदानीं? आम् वदामि महोदय। शास्त्रं करोति इति शास्त्रकरः। शास्त्रकारः अत्र कदाचित् कृत् अपि आगच्छति। शास्त्रकृत् शास्त्रकारः द्वे अपि उचितमेव। कृत् इति विष्णुसहस्रनामे अपि आगच्छति। कुत्र? भूतकृत्। भयकृत् भूतकृत्, भयकृत् भयनाशनः, भयकृत् का रुक्मिणी महोदय, मधुमती महोदय। भयं करोति इति भयकृत् अथवा भयंकरः। भयङ्कर। भाष्यं करोति इति भाष्यकारः अथवा भाष्यकृत्। उत्तमम्। भयं वा भाष्यं करोति इति भयकृत् वा भयंकरः भाष्यकृत् भाष्यकारः। रुक्मिणी, we have done this. महोदय, एकः प्रश्नः। करोति इति कारः किमर्थं आकारं दीर्घ आकारः अस्ति? instead of like सूत्रधरः सूत्रधारः, किमर्थम्? Is it again कारयति? भयं कारयति इति भयं प्रायः same like सूत्रधारः। same thing. Okay. प्रायः। And then so it will be also bhayam karayati or bhayam karoti. भाष्यकारः करोति इति किमर्थम् अत्र आत्वम् आगच्छति? न जानामि महोदय। भाष्यं करोति भाष्यकारः, किमर्थं भाष्यकरः नास्ति? भाष्यकारः also अस्ति। भाष्यकारः also अस्ति। So अर्थं समानं दृश्यते। अत्र पश्यन्तु, कृत् अपि आगन्तुं शक्नोति। भाष्यकर भाष्यकार अत्र एव दीयते। and kara who makes also krit bhashyakrit. So त्रीणि रूपाणि प्रायः सन्ति। आदिभगवत्पादस्य अपरनामः भाष्यकारः। अस्तु, we have done this. अग्रे रुक्मिणी महोदय। सर्वं जानाति इति सर्वज्ञः। सर्वज्ञः सत्यं। राजश्री महोदय। जलं ददाति इति जलदः। जलदः जलदा जलदं। जलदः कः? मेघः। मेघः। जलदा का अस्ति? नदी वा? प्रायः नदी। जलदं जलदं न जानामि। न, अहमपि न जानामि। कूपं लेक्स् सरस् वा? सरस्, but that's a pullinga pada. पुल्लिङ्गे मेघः।
ओ सागरः अपि अस्ति Any water body. एनी वाटर बॉडी The स्त्रीलिंगे fragrant glass. प्रायः स्त्रीलिंगे नदी वा कापि स्त्री वा भवेत् नपुंसकलिंगे A किमपि mountain. Jaladah mountain. Oh my goodness. Oh, न तस्य प्रायः नाम अस्ति okay, okay. अत्र मौण्टेन् इन् शाखा ऐलण्ड् तस्य नाम अस्ति अस्तु नपुंसकलिंगे प्रायः यत् किमपि नपुंसकलिंगं पदम् अस्ति यः जलं ददाति यत् जलं ददाति सः जलदम् तस्य क्रमः रामनारायण महोदय अनुपमा सर्वं जयति इति सर्वं जयः सर्वजयः वा सर्वजय जयति इत्यस्य धातुः कः G. जी वा जी जी सर्वजी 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 ओ न सर्वजी तदनन्तरं तस्य नाम अपि अस्ति अन्य अस्मिन् काले Sarvajit. Sarvajit. सर्वजित् धन्यवादः महोदय सर्वजित् रामु महोदय अम्बुनि जायते अम्बुजः अम्बुजः अम्बुजा अम्बुजम् अम्बुजम् अत्र तु अम्बुजः चन्द्रः ओके right because it looks like he comes from the water kimapi water body okay ambuja see samudra madhana samaye chandrah jayate kasmat jayate kasmat jayate kutah सागर मथन समये समुद्र मथन क्षीर समुद्र मथन समये कस्मात् समुद्रात् जायते अतः अम्बुजः वा सः no the samudram might have looked like Halusha during the mathana action I do not know चिन्ता नास्ति महोदय प्रश्नः सर्वं जयति इति सर्वजित् तादृशम् इन्द्रं जयति इति मेघनाथस्य नाम अपि इन्द्राणि इन्द्राणि जयति इति इन्द्रजित् परन्तु तत्रापि मृत्युञ्जयः इति शिवस्य नाम अस्ति किल तत्र मृत्युञ्जयति इति सत्यं मृत्युञ्जित् किमर्थं नास्ति मृत्युञ्जयः किमर्थम् अस्ति प्रायः भवति all these aswapada samasas we have to take it for granted at least some of them why it is that way unless we learn from the sutra astu तावदेव महोदय so ambuja इति ओके लक्ष्म्याः नाम किमर्थम् अम्बुजा न तत्र केवलं त्रिषु लिङ्गेषु पदं भवितुम् अर्हति इति द्रष्टव्यम् सर्वत्र अम्बुजा वा स्त्रीलिङ्गे देव्याः नाम इति सर्वदा न whatever सर्वदा न सर्वदा न परन्तु in general see
Lakshmi also came out of the ocean, no? Yeah. Whatever, think of it as whatever Strilinga pada came out of water. Evam chintayati. No. So there is no Bahuvrihi component there, huh? Katham. Katham? Because it's Chintayitva referring to Ah. it's referring to some, Anya. अस्तु चिन्तयित्वा कक्षायाः अन्ते वदतु अस्तु अग्रे चलामः Mahodaya, the last class, the Nandinyaha विशेषणः एकपदम् अस्ति तत्र it's given as a pullinga. अस्तु अन्ते पश्यामः अग्रे सरामः 25तमश्लोकः अस्ति अद्य तस्मात् पूर्वं पूर्वस्यां कक्षायां वयं कः श्लोकः दृष्टवन्तः कं श्लोकं दृष्टवन्तः दिलीपः सेवां करोति नन्दिन्याः सेवां करोति कीदृशं करोति आस्वादवद्भिः कवलैतृणानां तद् तत्तु तस्मात् पूर्वमस्ति यथा चक्रवर्तिनः मार्गे गच्छति चक्रवर्ती मार्गे गच्छति मार्गे गच्छन् समये यथा पौरकन्याः what is that भ्रष्टधान्याः क्षिपत्यः तथा दिलीपः वने गच्छन् समये अपि लताः दिलीपस्य उपरि पुष्पवृष्टिः कुर्वन्ति पुष्पवृष्टिं कुर्वन्ति सत्यं तदनन्तरं रघुवंशे केचन श्लोकाः सन्ति तत्र दिलीपस्य विवरणमस्ति नन्दिन्याः विवरणमस्ति वनस्य अपि विवरणमस्ति अहं कक्षानन्तरं एकं श्लोकं गृहकार्यरूपेण दास्यामि सुन्दरं श्लोकमस्ति तत्र अहम् एकं जालपुटं दर्शयामि मयापि दृष्टं महोदय सम्पूर्ण रघुवंशस्य अन्वयरचना अस्ति तस्मिन् जालपुटे अन्वयरचना अपि अस्ति वा सत्यम् आम् अस्ति तदनन्तरं किञ्चित् प्रेषयतु महोदय प्रेषयिष्यामि कुत्र अस्ति अत्र न दिस् इस् कुमारसम्भवम् अस्तु अनन्तरं प्रेषयिष्यामि तत्र वनस्य विषये सुन्दरं विवरणमस्ति तदनन्तरम् एषः श्लोकः अस्ति राजश्री महोदय पठतु कृपया
स्क्रीन् न दृश्यते। ओ क्षम्यताम्। इदानीं दृश्यते वा? आं महोदय। रघुवंशं 25 श्लोकः। आम्। तं व्रतं धारयतः प्रजार्थं समं महिष्या महनीयकीर्तेः सप्तव्यतीयुस्त्रिगुणानि तस्य दिनानि दीनोद्धरणोचितस्य उत्तमम्। धरणोचितस्य पुनः अन्तिमं पदं पठतु। दीनोद्धरणोचितस्य सम्पूर्णं पठतु। इत्थं व्रतं धारयतः प्रजार्थं समं महिष्या महनीयकीर्तेः सप्तव्यतीयुस्त्रिगुणानि तस्य दिनानि दीनोद्धरणोचितस्य। उत्तमम्। इत्थं व्रतं धारयतः प्रजार्थं समं महिष्या महनीयकीर्तेः सप्तव्यतीयुस्त्रिगुणानि तस्य दिनानि दीनोद्धरणोचितस्य। पूर्वस्मिन् श्लोके यथा मया उक्तं सर्वस्य विवरणम् अस्ति। तस्मात् पूर्वं तदपि अस्ति किल कीदृशं दिलीपः नन्दिन्याः सेवां करोति इति अपि एकं श्लोकं वयं पठितवन्तः। यथा सा तिष्ठति, यदा सा तिष्ठति तदा एव सः अपि तिष्ठति, यदा सः चलति तदा एव सः अपि चलति। तृणं रुचिकरं तृणं ददाति खादितुं, सर्वं रीत्या सेवां करोति। अत्र इत्थम् इति एवं रीत्या दिलीपः महिष्या नन्दिन्या क्षम्यतां सुदक्षिणया समं सः, समम् इत्युक्ते सः, सुदक्षिणया सह नन्दिन्याः इत्थम् एवं रीत्या सेवां करोति। सेवायां तस्य सप्त त्रिगुणानि 7 times 3 21 days एकविंशतिः दिनानि व्यतीयुः। व्यतीयुः इत्युक्ते विधिलिङ्ग् रूपं वा? अवगच्छत् अगच्छत् अगच्छत् अगच्छन् अगच्छन् सत्यं। So 7 times 3 21 days passed in the seva of Nandini that Dilipa was doing along with Sudakshina for Prajartham and Dinodharana, for Dinodharana. सामान्यार्थं पठतु महोदय। सामान्यार्थः एवं रीत्या यथा पूर्वेषु श्लोकेषु उक्तं सन्तानार्थं राज्यजनानाम् उद्धरणार्थं च नन्दिन्याः सेवा कुर्वन्तौ सुदक्षिणा दिलीपः च 21 दिवसानि व्यतीतवन्तौ। अवगतं वा? आं महोदय। सर्वेभ्यः अवगतं वा अर्थम्? आं महोदय। सुलभम् अस्ति श्लोकं। पदविच्छेदं करोतु महोदय। तं व्रतं धारयतः प्रजार्थं समं महिष्या महनीयकीर्तेः समस्तपदम् अस्ति।
सप्त व्यतीयुः त्रिगुणानि तस्य दिनानि दीनोद्धरणोचितस्य तदपि समस्तपदम् इति मन्ये। समस्तपदमेव पदस्य भागं दीन उद्धरण चितस्य उत्तमं दीन उद्धरण उचितस्य उत्तमम् अत्र महनीयकीर्तेः संधि संधि इत्थं व्रतम् अत्र अनुस्वारसन्धि व्रतं धारयतः तदपि अनुस्वारसन्धि प्रजार्थम् अनुस्वारसन्धि समम् अपि अनुस्वारसन्धि ईर्ष्या महनीयकीर्तेः तत्र नास्ति सप्त व्यतीयुः सकारादेशः विसर्गसकारादेशः त्रिगुणानि तस्य दिनानि दीनोद्धरणोचित तत्र नास्ति अत्र नास्ति वा तत्र समस्तपदम् इति दीन उद्धरण तत्र गुणसन्धि उद्धरण उचितस्य तत्रापि गुणसन्धि विसर्गसन्धि उत्वं गुणम् उद्धरण उचितस्य तत्र अत्र विसर्ग नास्ति मया टङ्कणदोषः अस्ति दीन उद्धरण उचितस्य विसर्गसन्धि नास्ति अत्र गुणसन्धि केवलं गुण टङ्कणदोष सुलभमेव किल महोदय धारयतः प्रजार्थं धारयतः प्रजार्थम् उपद्मानि एवं वा एवं वक्तव्यं वा धारयतः प्रजार्थं प्रजार्थं समं महिष्या उच्चारणसमये एव धारयतः प्रजार्थं कथं जानीमः तत्र उपद्मानीयः अस्ति वा न वा इति विसर्गस्य अनन्तरं अकार फकार अस्ति चेत् उपद्मानीयं अस्तु जिह्वामूलीय उपद्मानीय ककारः अस्ति चेत् जिह्वामूलीय पकारः अस्ति चेत् उपद्मानीय तत्तु उच्चारणसमये एव आमाम् so I don't know whether we should write it. I mean, लेखिष्यामि अस्तु तदनन्तरं व्याकरणांशाः प्रतिपदार्थः इत्थम् अव्ययम् इति मन्ये व्रतम् अकारान्त क्षम्यताम् इत्थम् इत्यस्य अर्थः कः एवं रीत्या अनेन प्रकारेण व्रतम् अकारान्त नपुंसक व्रतः व्रतं धारयतः प्रायः पुल्लिङ्गे वा अकारान्त पुल्लिङ्ग व्रतशब्दः द्वितीया एकवचनम् अर्थः व्रतम् इत्युक्ते नियमानि अनुसरन्ति नियमः संयमः व्रत इति नपुंसकलिङ्गे अपि अस्ति पुल्लिङ्गे अस्ति नपुंसकलिङ्गे अपि अस्ति अस्तु धारयतः
धारयतः धारयत् तकारान्त पुल्लिङ्ग धारयत् शब्दः षष्ठी एकवचनं धारयत् शत्रन्त रूपमिति मन्ये तत्र धातुः कः? धृ वा धारयति धृ। अतः धार आगच्छति चेत् निच् निजन्तमपि अस्ति। उत्तमम् उत्तमम्। प्रजार्थं धृ इति तस्य धृङ् इति मूलधातुः अस्ति। प्रथमं निच् प्रत्ययः धार् इति आगच्छति। तदनन्तरं शत्रुप्रत्ययः धारयतः पालयतः पालयतः नियमं पालयतः व्रतं धारयतः नियमं पालयतः। अत्र किम् अन्यं विवरणमपि अस्ति। ध्रियते इति दृढं भवति इति अर्थः। धारयति दृढं भवितुं प्रेरयति। सो व्रतं धारयतः। सो in order to किं वदामि तस्य क्लिष्टं नियमं सः दिलीपः स्वस्य उपरि सः स्थापितवान् किल। कोऽपि न उक्तवान् एवं रीत्या कष्टम् अनुभवतु इति कोऽपि न उक्तवान्। महर्षिणा उक्तं नन्दिन्याः सेवां करोतु इति एव। परन्तु एतत् सर्वं कार्यं कष्टरूपेण अस्ति। यदा सा नन्दिनी तिष्ठति तदा एव सः अपि तिष्ठति। यदा सा खादति तदा एव सः अपि खादति। पूर्वस्मिन् श्लोके अस्ति यदा सा निद्राति तदा एव सः अपि निद्रां करोति। यदा सा उत्तिष्ठवती प्रातःकाले झटिति सः अपि तस्मिन् काले एव उत्तिष्ठति। So he is doing the paricharya of Nandini with lot of pain, lot of work. So that is why it is being referred to as vratam. So it is not just seva, it is a vratam. निश्चयं साधनानि Sadhana. More than nischaya, it is a sadhana. महोदय अत्र दृढम् इति पदमस्ति किल, तस्य अर्थः किम्? अर्थं किं दृढं? निश्चयं with faith, with steadfastness. परन्तु तत्र इति चेत् तृतीय दकारः आगन्तव्यं किल, तत्र दृढं चतुर्थ धकारः न आगच्छति किल। अहं न जानामि, केवलं पृच्छन् अस्मि एव। दृढं वा तदेव मम प्रश्नः। प्रायः अन्यपदम् इति वा अहं चिन्तयन् अस्मि। अत्रापि टङ्कणदोषः अस्ति वा पश्यामः। प्रायः टङ्कणदोषः अपि भवेत्। धातुः तु ध्रुव एव किल, चतुर्थ वर्णः। किमर्थं तृतीयः वर्णः आगच्छति? न, यथा अर्थं तादृशं स्टेड्फास्ट् यदि अर्थम् अस्ति चेत् तृतीयतकारस्य एव पदं भवति इति मम मतिः। दृढम् इति। तदेव। अस्तु।
धन्यवादः। अग्रे प्रजार्थं अकारान्त पुल्लिंग प्रजार्थ शब्द चतुर्थी विभक्ति भवति वा? प्रजार्थं समस्तपदे चतुर्थी अत्र अच्छा विग्रहे प्रजार्थं चतुर्थी द्वितीया भवति अत्र द्वितीया प्रजार्थं द्वितीया एकवचनं प्रजार्थं पुत्रार्थं पुत्रार्थं नो चेत् संतानार्थं संतानं प्रजार्थ द्वितीया समं समम् अव्ययं वा? समं महिष्य समम् अत्र सः इत्यस्य पर्यायपदमस्ति। रामेण सह लक्ष्मणः वनं गच्छति एवम् अव्ययम् सहितं सह सार्धं साकं तत्र अत्र रामेण सह लक्ष्मणः वनं गच्छति तत्र सह तृतीया विभक्तौ आगच्छति किल रामेण सह सहितं सार्धं साकं तत्र एतत् सर्वमपि तृतीया विभक्तेन सह उपयुज्यते। So it is not just रामेण सह, रामेण साकं, रामेण सार्धं, रामेण सहितं एवं. So महिष्या समम् अस्ति. So this samam refers to Mahishi, Mahishya samam, Mahishya saha. महिष्या महिषी कारान्त स्त्रीलिंग महिषी शब्दः तृतीया एकवचनं पत्न्या तृतीया एकवचनं तृतीया एकवचनं क्षम्यतां मया द्वितीया श्रुतं तृतीया एकवचनं पत्न्या सुदक्षिणया महनीय कीर्तेः इकारान्त पुल्लिंग महनीय कीर्ति शब्दः षष्ठी एकवचनं अर्थः महत् प्रसिद्धः महत् प्रसिद्धेः कीर्तेः विभक्तिः का षष्ठी किल महत् प्रसिद्धस्य वयं कीर्ति उपयुज्य एकं पदं दृष्टवन्तः समासं श्रुतकीर्तिः तस्य विग्रहं किम्? श्रुता कीर्तिः यस्य सः श्रुतकीर्तिः श्रुतकीर्तिः यस्य सः सत्यं तस्य तत्र श्रुतकीर्तिः पुल्लिङ्गं वा स्त्रीलिङ्गम्? पुल्लिङ्गपदमेव स्त्रीलिङ्गे अपि श्रुतकीर्तिः एव नपुंसकलिङ्गे विसर्गं विना अस्ति पुल्लिङ्गे स्त्रीलिङ्गे श्रुतकीर्तिः अत्रापि महनीय कीर्तिः अत्रापि बहुव्रीहि एव महनीया कीर्तिः यस्य सः दिलीपस्य विषयः अस्ति सप्त नकारान्त नपुंसकलिंग सप्तन् शब्दः नपुंसकलिङ्गं वा लिङ्गम् अस्ति वा तस्य न त्रिषु लिङ्गेषु समानम् अस्ति सप्तविषयः बहुवचनं स्मरन्तु संख्या
विशेषणमस्ति किल, सप्त ऋषयः सप्त नद्यः एवं त्रिषु लिङ्गेषु उपयुक्तुं शक्यते, विशेषणं भवति। सप्तं धातुः प्रथम बहुवचनं। व्यतीयुः व्यतीयुः विधिलिङ्ग् शब्दं वा न जानामि। विधिलिङ्गे अपि अस्ति, लिट् लकारे अपि अस्ति। उपसर्गः अस्ति तत्र, वि उपसर्गं। वि उपसर्ग, अति इति धातुः, अति अति इति धातुः अहं न जानामि। आमां वि अति, वि अति इयुः इयुः। त्रिगुणानि दिनानि व्यतीयुः वाक्यमस्ति, बहुवचनमस्ति। बहुवचनमस्ति। व्यतीतानि इति श्रुतं किल, व्यतीतानि लकाररूपे व्यतीयुः अस्ति। उत्तमं। वि अति इ लिट् लकारे, विधिलिङ्ग् लकारे अपि अस्ति, परस्मै प्रथमा बहुवचनं, गतितानि गतानि, त्रिगुणानि दिनानि गतितानि, सो 21 days passed। सप्त त्रिगुण, क्षम्यतां, सप्त त्रिगुणानि दिनानि व्यतीयुः, त्रिगुणानि दिनानि गतितानि गतानि, सो 21 days passed इत्यर्थः। अस्तु महोदय। त्रिगुणानि अकारान्त नपुंसकलिङ्ग त्रिगुणशब्दः प्रथमा बहुवचनं। सत्यं, त्रिगुणानि सप्त त्रिगुणानि व्यतीयुः, तत्र सप्त त्रिगुणानि कर्ता अस्ति, सो 21 days passed इत्यर्थः। अत्र गुणशब्दस्य भिन्न अर्थमस्ति, गुणितम् इत्यर्थे स्वीकर्तव्यं। सो त्रिभिः गुणितानि त्रिगुणानि, सो मल्टिप्लैड बाय 3 इत्यर्थः। सो सप्त त्रिगुणानि 7 मल्टिप्लैड बाय 3 अस्ति। विंशतिः इति न वदति कविः, इतः पूर्वमपि वयं दृष्टवन्तः। कुत्र कोऽपि स्मरति वा? नंबर डायरेक्ट न दत्तवान् कविः, इनडायरेक्टली दत्तवान्। रामायणे आगच्छति, संक्षेप रामायणे आगच्छति। रामस्य कति वर्षाणि वनवासम् आसीत्? 14 वर्षं। परन्तु तत्र 14 इति न दीयते, 9 इति दीयते। 9 अनन्तरमपि 10,000 वर्षाणि 10 वर्षशतानि च इति रामस्य सत्यं 11,000 years डायरेक्टली न उच्यते, सत्यं। पट्टाभिषेकसमये पट्टाभिषेकसमये मया श्रुतं कुत्रापि केवलं तत्र 9 and 5 14 तत्र केवलं छन्दस्य विषये एव न, किमपि अस्ति तस्य 14 is अशुभम् or something like that, for that अहं सम्यक् न स्मरामि, अतः एव 9 and 5 इति लिख्यते। नवपञ्चवारम् इति उच्यते फॉर माहेश्वर सूत्राणि। किमर्थं 9 इति उच्यते तत्र? ननादवारं ननादडक्कां 9 वारं। किमर्थं 9 इति लिख्यते तत्र?
significance छन्दस् छन्द केवलं there it- छन्दस् छन्दस् तु अस्ति केवलं there छन्दस् वा so is there a specific किं वदामि शुभं सूचयति वा न वा पञ्च इति न जानामि महोदय। तत् श्लोके न सूचयति इति अहं मन्ये that shloka it's really feels like it is for the chandas, you know. अस्तु अस्तु Nrityavasare Nataraja Rajo Vinadatakam Navapanchava. अनन्तरं श्लोकं प्रेषयतु महोदय Aha. Astu Maharaj. तस्य त्यजामः दिनानि दिनानि अकारान्त नपुंसकलिङ्ग दिनं शब्दः दिनशब्दः प्रथमा बहुवचनं दिनानि दिनानि अहः अहः अपि अस्ति अहन् इति प्रातिपदिकं सत्यं अहः अहम् अहानि अहानि दिवसाः पुल्लिङ्गे Ahani, they say. Ditiye ahani, tritiye ahani, especially after the rituals, the rites they say. आम् महोदय Ditiye ahani, tritiye ahani, dashame ahani. what rights महोदय लास्ट् रैट्स् Maranananda kriya samayi. Sankalpe. अस्तु अन्तिमं पदं दीन उद्धरणः उचितस्य अत्रापि विसर्ग नास्ति I don't know why it came दीनोद्धरण उचितस्य इत्येव स्वीकरोतु अकारान्त पुल्लिङ्ग दीनोद्धरण उचित शब्दः षष्ठी एकवचनं षष्ठी एकवचनं दीनानाम् उद्धरणं यः दीनानाम् उद्धारणं करोति तत्र उचित शब्दस्य किम् अर्थं तत्र अर्थः कः तत्र दीन उद्धरण तत्कार्ये वः सम्यक् करोति और द राइट पर्सन अस्तु सः इत्युक्ते अन्यः अर्थः अपि अस्ति युक्तः इति अस्तु सः एव दीनोद्धरणं कर्तुं युक्तः षष्ठी एकवचनं सत्यं ये कष्टे सन्ति तेषाम् उद्धरणे युक्तः अस्ति सत्य महनीयकीर्तेः दीनोद्धरणोचितस्य these are both विशेषण कस्य विशेषणानि राजा दिलीपस्य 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 सप्त त्रिगुणानि दिनानि व्यतीयुः एवं समासं करोतु प्रजार्थं पुत्रार्थं पुत्राय अयं प्रजाय अयं प्रजाय बहुवचनं किल केवलम् एकस्य प्रजाय प्रजाभ्यः प्रजा सारी क्षम्यतां प्रजा स्त्रीलिङ्गं पदमस्ति किल ओ प्रजा स्त्रीलिङ्गं प्रजाय सम्यक् एव किल प्रजाभ्य अयम् इति महोदय उक्तवती किल सम्यक् एव किल तद् अयं वा अयं नास्ति सत्यम् अस्ति इयम् इमे इयं प्रजायै प्रजेभ्यः इयम् इदम् इदं वा अस्तु व्रतं क्षम्यतां प्रजार्थं व्रतं नपुंसकलिङ्गं पदमस्ति
So idam, so iyam is not for praja, right? So iyam refers to vratam, mama doshaha. So vratam napumsakalingam, prajayai idam vratam. So idameva. न प्रजार्थ शब्द नपुंसकं वा? That is what we saw, I think. Napumsakam ditya ekavachanam. अस्तु. So vratam is pullinga athava napumsakalinge, both. So that means this also could be prajartam api pullinga अत्र एकः विषयः अस्ति. यत्र क्रियाविशेषणम् अस्ति चेत् तत्र नपुंसकलिङ्गं द्विवचनं द्वितीया विभक्तिः भवति. Oh yes, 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 yes. पुनः वदतु. यत्पदं क्रियाविशेषणम् अस्ति तत् नपुंसकलिङ्गे द्वितीया विभक्तौ भवति. एकवचनम् अपि. क्रियाविशेषणम् अत्र प्रजार्थं क्रियाविशेषणं वा? धारयति पदस्य क्रियाविशेषणम् अस्ति. So vratam api should be the same. नपुंसकलिङ्गमेव स्वीकुर्मः. अतः एव प्रजायै इदं व्रतम् इति भवति. सत्यम्. So सम्यक् वा? No, so maybe perhaps you should add kriya pada viseshanam for vratam also, so we would remember. अस्तु. महनीय कीर्तेः. महनीय महतः कीर्तेः वा? महनीय इति पदं स्वीकरोति, एवमेव स्वीकरोति. श्रुतकीर्ति सदृशम्. श्रुतः कीर्तिः यस्य सः. न कीर्ति इति स्त्रीलिङ्गपदम् अस्ति. महनीया कीर्तिः यस्य सः. कीर्तेः अस्ति यस्य सः तस्य. कः समासः? महनीया कीर्तिः यस्य सः बहुव्रीहि षष्ठी सामान्य षष्ट्यर्थ बहुव्रीहि. समानाधिकरण षष्ट्यर्थ बहुव्रीहि. सत्यम्. त्रिगुणानि. अत्र नूतन समासं तु पुरातनमेव, परन्तु किञ्चित् कष्टमस्ति. त्रिगुणानि त्रयाणां गुणानां समाहारः वा? यदि एवं स्वीकुर्मः चेत् किं भवति? लिङ्गं वचनं किं भवति? त्रिगुणं भवति. त्रिगुणं भवति. त्रिगुणं भवति. तानि त्रयाणां गुणानां समाहारः तानि. परन्तु अर्थं पश्यतु. त्रिभिर्गुणितानि, त्रिभिः गुणितानि. समाहारं न भवति. समाहारं न भवति. सो पूर्वपदं यदि संख्यावाचकपदम् अस्ति चेत् सर्वदा द्विगु समाहारद्विगु न भवति. तदपि वयं दृष्टवन्तः. किञ्चित् कष्टमेव अस्ति. त्रयः गुणाः इत्युक्ते आवृत्तयः. 3 times येषां तानि.
that which is multiplied 3 times. So sapta trigunani iti. Oh. No, we don't have to take it like that. परन्तु अत्र सप्तत्रिगुणानि समस्तपदं नास्ति. Okay. त्रिगुणानि एव समस्तपदम् अस्ति. त्रयः गुणाः येषां. So that which is multiplied 3 times by 3. अत्र गुणाः इत्युक्ते आवृत्तयः, how many times इत्यर्थः. अत्रापि षष्ट्यर्थ समानाधिकरण बहुव्रीहि. How come bahuvrihi? It just refers to the number. No, that which is multiplied 3 times or that which is repeated 3 times. Okay. It refers to dinani, not a number. Okay. Okay. Yeah. सर्वेभ्यः अवगतं वा? This refers to dinani, not to the number. That which is multiplied 3 times or repeated 3 times. Antimam deenodharana uchitasya. दीनोद्धरण दीनानाम् उद्धरणं करोति यः येन दीनानाम् उद्धरणं. Take 2 at a time, no? उद्धरण दीन उद्धरण दीनानाम् उद्धरणं. दीनानाम् उद्धरणं दीनोद्धरणं. परन्तु अत्र दीनानाम् उद्धरणं बहुव्रीहि नास्ति किल? सत्यं. सो यत्र 3 पदानि सन्ति, so we take 2 at a time किल? आं महोदय. सर्वदा 2 at a time only. दीनानाम् उद्धरणं दीनोद्धरणं षष्ठी तत्पुरुष. दीनोद्धरण and uchitasya, how do you combine? दीनोद्धरणां दीनोद्धरणानां अत्र येन न दीनोद्धरण. अत्र उचित इत्युक्ते युक्तः, one who is the most appropriate person, who is the best person for it. दीनोद्धरणस्य उचितः, धरणानाम् उचितः. किमर्थं? कुत्र बेस्ट आगच्छति? युक्तः इत्यर्थे कः समासे? दानशूरः. दानशूरः. तत्र विग्रहं किम्? रणशूरः. दानेशूरः. दानेशूरः सप्तमी. अत्रापि उचितः युक्तः, the most appropriate person, the best person. एवं दीनोद्धरणे उचितः. महोदय एकक्षणं. दीनोद्धरणे उचितः तस्य सप्तमी तत्पुरुषः. वदतु महोदय. Uchita, it's not intention. Intention what? Intention. Uchita means that is what he wants to do. No. Atra, see, Uchita has many meanings. Atra yuktaha iti artha. Okay. Avagatam va? एषः समासः. अस्तु, झटिति प्रश्नान् पृच्छतु. क्रियापदं व्यतीयुः, कानि व्यतीयुः, दिनानि व्यतीयुः, कीदृशानि दिनानि,
त्रिगुणान् न कीदृशानि दिनानि त्रिगुणानि सप्त त्रिगुणानि कति कति दिनानि व्यतीयुः सप्त त्रिगुणानि सप्त त्रिगुणानि प्रजार्थं किमर्थं धारयतः महनीयकीर्तेः So these are all in Shashti. So kasya will come, right? आम् महोदय कस्य दिनानि व्यतीयुः तस्य दिनानि व्यतीयुः कीदृशस्य तस्य दिनानि व्यतीयुः महनीयकीर्तेः पुनः कीदृशस्य दिनानि व्यतीयुः दीनोद्धारण उचितस्य पुनः कीदृशस्य दिनानि व्यतीयुः धारयतः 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 किमर्थं धारयत प्रजार्थं धारयत कस्य सह कया सह धारयतः महिष्या सह धारयतः महिष्या समम् अस्ति किल अत्र महिष्या समं धारयतः उत्तमं कथं धारयत इत्थं धारयत उत्तमं कथं धारयतः इत्थं यथा पूर्वस्मिन् श्लोके उक्तं श्लोकेषु उत्तमं किमर्थं कानि व्यतीयुः दिनानि व्यतीयुः कति दिनानि सप्त त्रिगुणानि दिनानि कस्य तस्य दिलीपस्य कीदृशस्य तस्य महनीयकीर्तेः पुनः दीनोद्धरणचित्तस्य दीनोद्धरणचित्तस्य पुनः कीदृशस्य धारयतः किं धारयतः व्रतं धारयतः कथं व्रतं धारयतः इत्थं सो कथं यू सेड इन द एंड चिंता नास्ति किमर्थं धारयतः प्रजार्थं कया समं व्रतं धारयतः महिष्या समम् अन्वयक्रमः कः इत्थं So build it up now. So Trigunani Dinani Vyatiyuhu. That's the most basic sentence. Tam tasya tasya mahaniya kirtehe dinodharana uchitasya dinani vyatiyuhu. Na. तस्य महिष्या सह व्रतं प्रजार्थं व्रतं धारयतः दीनोद्धारण उचितस्य महनीय कीर्तेः दिनानि व्यतीयुः सप्त त्रिगुणानि दिनानि व्यतीयुः सत्यम् इत्थं प्रजार्थं महिष्या समं व्रतं धारयतः महनीयकीर्तेः दीनोद्धरण उचितस्य तस्य सप्त त्रिगुणानि दिनानि व्यतीयुः सत्यम् उत्तमम् तात्पर्यम् अनेन प्रकारेण पत्न्या सह नियमं पालयतः पूज्य यशसः दीनानां दैन्य विमोचने विदितस्य दिलीपस्य 21 दिवसानि गतितानि अवगतं वा अत्र प्रश्नाः सन्देहाः सन्ति वा सुलभमेव किल मधुमती महोदय अग्रिमसप्ताहे करोति वा भवती प्रयत्नं करोमि उत्तमं समाधानम् सो मंगलश्लोकम् उक्त्वा समापयामः
ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ओम शांति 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 हरि ओम श्री गुरुभ्यो नमः हरि ओम धन्यवादाः धन्यवादः